ओम श्रौत्रारहन्ति चणैरोम्नेर्महर्षिभिर्हरिवन्तो स्तूयमानोऽप्यगुणो विभुर्विजयदेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र चुरादिप्रकरणं पठन्तः स्मः निगन्ते। प्रकरणस्यास्य अस्माकं क्रमे 34 पाठः गतपाठः प्रवृत्तः। अस्मिन् 34 पाठे आदौ भाषार्थकाः केचन ये धातवः पठिताः तेषु अन्तिमः धातुः नलभाषार्थः इति पठितः। तदनन्तरं पूरी आप्यायने रुजहिंसायां श्वद आस्वादने अत्र स्वाद इत्यपि कथयन्ति, तेन लुङि कश्चन भेदः भवति इति आस्वदीयाः धातवः पठिताः। तदनन्तरं तत्र गणसूत्रं पठितम्। आधृषाद्वा नाम इत आरभ्य युज इति धातोरारभ्य धृष इति धातुम् अभिव्याप्य ये धातवः सन्ति ते विभाषितणिच्काः वर्तन्ते अथवा विकल्पितणिच्काः वर्तन्ते। अतः णिजपक्षे अपि णिजभावपक्षे अपि रूपाणि तत्र भविष्यन्ति इति एतेन सूत्रेण अस्माकं कृते सूचितम्। आम्, ततः अत्र युज पृच संयमने अत्र नाम आधृषीयगणे अर्चपूजायां शः मर्षणे एते धातवः पठिताः। ईरक्षेपे क्षेपार्थकः एषः धातुः पठ्यमानः अस्माभिः वर्तते। तत्र गतपाठस्य अन्ते व्याख्यायाः इमाः पङ्क्तयः प्रवृत्ताः। अर्चपूजायामिति अयम् अनुदात्तेदिति शाकटायनः अर्चयते अर्चते। अस्य भ्वादौ पाठः अनार्षः अनैनैव सिद्धेः न च परस्मैपदार्थं भ्वादौ अर्चेः पाठः इति वाच्यं। भ्वादौ तस्याप्यात्मनेपदीयतायाः शाकटायनसम्मतत्वेन माधवोक्तेः। एवम् अत्रत्यानाम् आधृषीयाणां भ्वादौ परस्मैपदेषु पाठः प्रामादिक एव इत्याहुः। नाम एवं केचन कथयन्ति। एतावान् विशेषः प्रवृत्तः 34 गते पाठे। अधुना तावत् चुरादिप्रकरणस्यास्य अस्मत्क्रमे 35 पाठः आरब्धो भवति। तत्र ईर इति धातोः लङ् आरभ्यरूपाणि अस्माभिः वक्तव्यानि सन्ति। तत्र लङि परस्मैपदपक्षे आटि वृद्धौ च ऐरयत् ऐरयताम् ऐरयन् ऐरयः ऐरयतम् ऐरयत ऐरयम् ऐरयाव ऐरयाम इति परस्मैपदपक्षे आत्मनेपदपक्षे ऐरयत ऐरयेताम् ऐरयन्त ऐरयथाः ऐरयेथाम् ऐरयध्वम् ऐरये ऐरयावहि ऐरयामहि इति आत्मनेपदपक्षे। विधिलिङ्गि परस्मैपदपक्षे ईरयेत् ईरयेताम् ईरयेयुः ईरयेः ईरयेतम् ईरयेत ईरयेयम् ईरयेव ईरयेम। आत्मनेपदपक्षे ईरयेत ईरयेयाताम् ईरयेरन् ईरयेथाः ईरयेयाथाम् ईरयेध्वम् ईरयेय ईरयेवहि ईरयेमहि। ततः
आशीर्लिङ्गि परस्मैपदपक्षे ईर्यात् ईर्यास्ताम् ईर्यासुः ईर्याः ईर्यास्तं ईर्यास्ता ईर्यासम् ईर्यास्व ईर्यास्म आत्मनेपदपक्षे ईरयीषीष्ट ईरयीषीयास्ताम् ईरयीषीरन् ईरयीषीष्ठाः ईरयीषीयास्थाम् ईरयीषीढ्वम् ईरयीषीय ईरयीषीवहि ईरयीषीमहि। ततः लुङि परस्मैपदपक्षे ऐरिरत् ऐरिरताम् ऐरिरन् ऐरिरः ऐरिरितम् ऐरिरिता ऐरिरम् ऐरिराव ऐरिराम आत्मनेपदपक्षे ऐरिरता ऐरिरेताम् ऐरिरन्त ऐरिरथाः ऐरिरेथाम् ऐरिरिध्वम् ऐरिरे ऐरिरावहि ऐरिरामहि। ततः लृङि ऐरयिष्यत् ऐरयिष्यताम् ऐरयिष्यन् ऐरयिष्यः ऐरयिष्यतम् ऐरयिष्यत ऐरयिष्यम् ऐरयिष्याव ऐरयिष्याम इति इमानि रूपाणि भवन्ति। ततः णिजभावपक्षे लटि ईरति ईरत् ईरति ईरतः ईरन्ति ईरसि ईरथः ईरथ ईरामि ईरावः ईरामः। ततः लिटि इजादिः एषः धातुः किञ्च गुरुमान् अपि अतः अत्र आम् प्रत्ययः भविष्यति। ततः कृभ्वस्तिनाम अनुप्रयोगः भविष्यति। क्रियः अनुप्रयोगे आम् प्रत्ययवदक्रियोनुप्रयोगस्य इति शास्त्रद्वारा उभयपदित्वं भवति। यतोहि ईर् इति स्वयमेव अपि उभयपदित्वं भजते धातुः नैव ईर् इति उभयपदित्वं न भजते परन्तु अनुप्रयुक्तस्य क्रियः उभयपदित्वमस्ति। परन्तु आम् प्रत्ययवदक्रियोनुप्रयोगस्य इत्युक्तं खलु अयम् ईरधातुः णिजभावपक्षे तु परस्मैपदी एव खलु अतः तत्र क्रियः परस्मैपदप्रत्ययः एव अत्र भविष्यति इत्यपि स्मर्तव्यम्। णिजभावपक्षे णिचिस् तु सति णिचश्च इति उपतिष्ठते एव खलु। अस्तु ईराञ्चकार ईराञ्चक्रतुः ईराञ्चक्रुः ईराञ्चकर्थ ईराञ्चक्रतुः ईराञ्चक्र ईराञ्चकार ईराञ्चकर ईराञ्चकृप ईराञ्चकृम। भुवि लिटि ईरां बभूव ईरां बभूवतुः ईरां बभूवुः ईरां बभूविथ ईरां बभूवथुः ईरां बभूव ईरां बभूव ईरां बभूविव ईरां बभूविम। असि लिटि ईरामास ईरामासतुः ईरामासुः ईरामासिथ ईरामासथुः ईरामास ईरामास ईरामासिव ईरामासिम। ततः अग्रे लुटि ईरिता ईरितारौ ईरितारः ईरितासि ईरितास्थः ईरितास्थ ईरितास्मि ईरितास्वः ईरितास्मः। लृटि ईरिष्यति ईरिष्यतः ईरिष्यन्ति ईरिष्यसि ईरिष्यथः ईरिष्यथा ईरिष्यामि ईरिष्यावः ईरिष्यामः। ततः लिटः अनन्तरं विधिलिङ्गलकारः भवति। तत्र नैव लोट्लकारः भवति। लृटः अनन्तरम् ईरतु ईरतात् ईरताम् ईरन्तु ईर ईरतात् ईरतम् ईरत ईराणि ईराव ईराम। लङि ऐरत् ऐरताम् ऐरन् ऐरः ऐरतम् ऐरत ऐरम् ऐराव ऐराम। विधिलिङ्गि ईरेत् ईरेताम् ईरेयुः ईरेः ईरेतम् ईरेत ईरेयम् ईरेव ईरेम। आशीर्लिङ्गि ईर्यात् ईर्यास्ताम् ईर्यासुः ईर्याः ईर्यास्तम् ईर्यास्त ईर्यासम् ईर्यास्व ईर्यास्म। लुङि ऐरीत् ऐरिष्टाम् ऐरिषुः ऐरीः ऐरिष्टम् ऐरिष्ट ऐरिषम् ऐरिष्व ऐरिष्म। लृङि ऐरिष्यत् ऐरिष्यताम् ऐरिष्यन् ऐरिष्यः ऐरिष्यतम् ऐरिष्यत ऐरिष्यम् ऐरिष्याव ऐरिष्याम इति
ईर् क्षेपार्थकस्य धातोः रूपाणि भवन्ति। अग्रे धातुः दृश्यते ली द्रवीकरणे इति। अस्य मूले लालयति लयति लेता एतानि रूपाणि दृश्यमानानि सन्ति। तत्र व्याख्याता कथयति ली द्रवीकरणे लालयति लीलोः लुक्लुको लीलोर्लुक् कथमस्ति सूत्रं लीलोर्नुग्लुकावन्यतरस्यां स्नेहनिपातने नुगागमः भवति। कथयति व्याख्याता इति नुक् तु न लासाहचर्यात् हेतुमण्णौ एव प्रवृत्तेः एवं खलु, अन्यथा लालयति इति भवति स्म एवं खलु। तत्र अस्तु आदौ णिच् पक्षे रूपाणि अत्र वदामः। तदेव णिचि उपधावृतो आयादेशे च लाई इति धातुः भवति, लायि इति। तस्य लटि परस्मैपदपक्षे लाययति लाययतः लाययन्ति लाययसि लाययथः लाययथ लाययामि लाययावः लाययामः। आत्मनेपदपक्षे लाययते लाययेते लाययन्ते लाययसे लाययेथे लाययध्वे लायये लाययावहे लाययामहे। ततः लिटि परस्मैपदपक्षे लाययाञ्चकार लाययाञ्चक्रतुः लाययाञ्चक्रुः लाययाञ्चकर्थ लाययाञ्चक्रतुः लाययाञ्चक्र लाययाञ्चकार लाययाञ्चकर लाययाञ्चकृभ लाययाञ्चकृम। भुविलिटि लाययां बभूव लाययां बभूविव लाययां बभूविम लाययां बभूव लाययां बभूवतुः लाययां बभूवुः लाययां बभूविथ लाययां बभूवतुः बभूवथुः लाययां बभूव लाययां बभूव लाययां बभूविव लाययां बभूविम। असिलिटि लाययामास लाययामासतुः लाययामासुः लाययामासिथ लाययामासथुः लाययामास लाययामास लाययामासिव लाययामासिम। लुटि नैव लिटि आत्मनेपदपक्षे लाययाञ्चक्रे लाययाञ्चक्राते लाययाञ्चक्रिरे लाययाञ्चकृषे लाययाञ्चक्राथे लाययाञ्चकृढ्वे लाययाञ्चक्रे लाययाञ्चकृवहे लाययाञ्चकृमहे। ततः लुटि परस्मैपदपक्षे लाययिता लाययितारौ लाययितारः लाययितासि लाययितास्थः लाययितास्था लाययितास्मि लाययितास्वः लाययितास्मः। आत्मनेपदपक्षे लाययिता लाययितारौ लाययितारः लाययितासे लाययितासाथे लाययिताध्वे लाययिताहे लाययितास्वहे लाययितास्महे। लृटि परस्मैपदपक्षे लाययिष्यति लाययिष्यतः लाययिष्यन्ति लाययिष्यसि लाययिष्यथः लाययिष्यथ लाययिष्यामि लाययिष्यावः लाययिष्यामः। आत्मनेपदपक्षे लाययिष्यते लाययिष्येते लाययिष्यन्ते लाययिष्यसे लाययिष्येथे लाययिष्यध्वे लाययिष्ये लाययिष्यावहे लाययिष्यामहे। लोटि परस्मैपदपक्षे लाययतु लाययतात् लाययतां लाययन्तु लायय लाययतात् लाययतं लाययत लाययानि लाययाव लाययाम। आत्मनेपदपक्षे लाययतां लाययेतां लाययन्तां लाययस्व लाययेथां लाययध्वं लाययै लाययावहै लाययामहै। ततः लङि परस्मैपदपक्षे अलाययत् अलाययताम् अलाययन् अलाययः अलाययतम् अलाययत अलाययम् अलाययाव अलाययाम। आत्मनेपदपक्षे अलाययत अलाययेताम् अलाययन्त अलाययथाः अलाययेथाम् अलाययध्वम् अलायये अलाययावहि अलाययामहि। ततः विधिलिङि परस्मैपदपक्षे लाययेत लाययेतां लाययेरन् लाययेयुः लाययेः लाययेतं लाययेत लाययेयं लाययेव लाययेम। आत्मनेपदपक्षे
लाययेत लाययेयातां लाययेरन् लाययेथाः लाययेत्थां लाययेध्वं लाययेय लाययेवहि लाययेमहि तथा। आशीर्लिङ्गे परस्मैपदपक्षे लाय्यात् लाय्यास्तां लाय्यासुः लाय्याः लाय्यास्तं लाय्यास्ता लाय्यासं लाय्यास्व लाय्यास्म। आत्मनेपदपक्षे लाययीषीष्ट लाययीषीयास्तां लाययीषीरन् लाययीषेष्ठाः लाययीषीयास्थां लाययीषीड्भं लाययीषीय लाययीषीवहि लाययीषीमहि। लुङि परस्मैपदपक्षे अलीलयत् अलीलयताम् अलीलयन् अलीलयः अलीलयतम् अलीलयता अलीलयम् अलीलयाव अलीलयाम। आत्मनेपदपक्षे अलीलयत अलीलयेताम् अलीलयन्त अलीलयथाः अलीलयेथाम् अलीलयध्वम् अलीलये अलीलयावहि अलीलयामहि। ततः लृङि परस्मैपदपक्षे अलाययिष्यत् अलाययिष्यताम् अलाययिष्यन् अलाययिष्यः अलाययिष्यतम् अलाययिष्यत अलाययिष्यम् अलाययिष्याव अलाययिष्याम। आत्मनेपदपक्षे अलाययिष्यत अलाययिष्येताम् अलाययिष्यन्त अलाययिष्यथाः अलाययिष्येथाम् अलाययिष्यध्वम् अलाययिष्ये अलाययिष्यावहि अलाययिष्यामहि इति इमानि अत्र रूपाणि भवन्ति। तत्र णिजभावपक्षे अधुना रूपाणि वक्तव्यानि सन्ति। तत्र ली इति धातुः भवति खलु, अतः ली इत्यतः तत्र तिपि शपि धातोः गुणः ले अति अयादेशः लेयति क्षन्तव्यः लयति वा न वा। व्याख्याता तु लुटि विशेषं कथयन् अस्ति। किं कथयति? लेतेति विभाषा लीयतेः इति आत्मं तु न। कुतः? तत्र श्नाश्यन्विकरणयोरेव यकानिर्देशः इति भाष्यात् नाम भाष्यात् तथा ज्ञायते। अस्तु, तर्हि लटि लयति लयतः लयन्ति लयसि लयथः लयथः लयामि लयावः लयामः। मूले लयति लेता इति रूपद्वयं दत्तमस्ति। अस्तु, लिटि नाम निजभावपक्षे लिटि लिलाय लिलयतुः लिल्युः लिलयथ लिलयथुः लिल्या उत्तमपुरुषे लिलाय लिलय लिलयिव लिलयिम। ततः लुटि लेता लेतारौ लेतारः लेतासि लेतास्तः लेतास्थ लेतास्मि लेतास्वः लेतास्मः। लृटि लेष्यति लेष्यतः लेष्यन्ति लेष्यसि लेष्यथः लेष्यथः लेष्यामि लेष्यावः लेष्यामः। लोटि लयतु लयतात् लयतां लयन्तु लयलयतात् लयतन् लयत लयानि लयाव लयाम। लङि अलयत् अलयताम् अलयन् अलयः अलयतम् अलयता अलयम् अलयाव अलयाम। विधिलिङि लयेत् लयेतां लयेयुः लयेः लयेतं लयेत लयेयं लयेव लयेम। आशीर्लिङि लीयात् लीयास्तां लीयासुः लीयाः लीयास्तं लीयास्त लीयासं लीयास्व लीयास्म इति विधिलिङि। नैव इति आशीर्लिङि। एतत् विधिलिङि तु लयेत् लयेताम् इत्यादीनि उक्तानि खलु। अस्तु, अधुना लुङि अलैषीत् अलैशिष्टाम् अलैशिषुः अलैषुः अलैषीः अलैष्टम् अलैष्ट अलैषम् अलैष्व अलैष्म। लृङि अलेष्यत् अलेष्यताम् अलेष्यन् अलेष्यः अलेष्यतम् अलेष्यत अलेष्यम् अलेष्याव अलेष्याम इति इमानि रूपाणि भवन्ति। अग्रे धातुः अस्ति वृजीवर्जने वर्जनार्थकः वर्तते। वर्जयति वर्जति इत्यस्ति। ईदित् अयं धातुः वर्तते। वस्तुतः ईदित् करणम् अत्र चिन्तनीयम्।
यतो हि आदर्शाद्वा इति गणसूत्रेणैव णिज्विकल्पः भवति खलु। णिजभावपक्षे श्वीदितो निष्ठायाम् इत्यादिकस्य प्रवृत्त्यर्थम् ईदित् करणं स्यात् इति वक्तव्यम्। अस्तु, वृज इति जकारान्तः वस्तुतः अयं धातुः अनुबन्धस्य लोपकारणात्, अतः णिचि लघुपदगुणे च सति वर्जि इति धातुः सिद्धो भवति। अस्य लटिपरस्मैपदपक्षे वर्जयति वर्जयतः वर्जयन्ति वर्जयसि वर्जयर्थः वर्जयथ वर्जयामि वर्जयावः वर्जयामः। आत्मनेपदपक्षे वर्जयते वर्जयेते वर्जयन्ते वर्जयसे वर्जयेथे वर्जयध्वे वर्जये वर्जयावहे वर्जयामहे। ततः लीटिपरस्मैपदपक्षे वर्जयाञ्चकार वर्जयाञ्चक्रुतुः वर्जयाञ्चक्रुः वर्जयाञ्चकर्थ वर्जयाञ्चक्रुतुः वर्जयाञ्चक्र वर्जयाञ्चकार वर्जयाञ्चकर वर्जयाञ्चकृव वर्जयाञ्चकृम। भुवि लिटि वर्जयां बभूव वर्जयां बभूवतुः वर्जयां बभूवुः वर्जयां बभूविध वर्जयां बभूवतुः वर्जयां बभूव वर्जयां बभूव वर्जयां बभूविव वर्जयां बभूविम। असिलिटि वर्जयामास वर्जयामासतुः वर्जयामासुः वर्जयामासिथ वर्जयामासथुः वर्जयामास वर्जयामास वर्जयामासिव वर्जयामासिम। आत्मनेपदपक्षे वर्जयाञ्चकार वर्जयाञ्चक्रे वर्जयाञ्चक्राते वर्जयाञ्चक्रिरे वर्जयाञ्चकृषे वर्जयाञ्चक्राथे वर्जयाञ्चकृष्ठे वर्जयाञ्चक्रे वर्जयाञ्चकृवहे वर्जयाञ्चकृमहे। ततः लुटिपरस्मैपदपक्षे वर्जयिता वर्जयितारो वर्जयितारः वर्जयितासि वर्जयितास्थः वर्जयितास्था वर्जयितास्मि वर्जयितास्वः वर्जयितास्मः। आत्मनेपदपक्षे वर्जयिता वर्जयितारो वर्जयितारः वर्जयितासे वर्जयितासाथे वर्जयिताध्वे वर्जयिताहे वर्जयितास्वहे वर्जयितास्महे। लृटिपरस्मैपदपक्षे वर्जयिष्यति वर्जयिष्यतः वर्जयिष्यन्ति वर्जयिष्यसि वर्जयिष्यथः वर्जयिष्यथ वर्जयिष्यामि वर्जयिष्यावः वर्जयिष्यामः। आत्मनेपदपक्षे वर्जयिष्यते वर्जयिष्येते वर्जयिष्यन्ते वर्जयिष्यसे वर्जयिष्येथे वर्जयिष्यध्वे वर्जयिष्ये वर्जयिष्यावहे वर्जयिष्यामहे। ततः लोटिपरस्मैपदपक्षे वर्जयतु वर्जयतात् वर्जयतां वर्जयन्तु वर्जय वर्जयतात् वर्जयतं वर्जयत वर्जयानि वर्जयाव वर्जयाम। आत्मनेपदपक्षे वर्जयतां वर्जयेतां वर्जयन्तां वर्जयस्व वर्जयेतां वर्जयध्वं वर्जयै वर्जयावहै वर्जयामहै। ततः लङिपरस्मैपदपक्षे अवर्जयत् अवर्जयताम् अवर्जयन् अवर्जयः अवर्जयतम् अवर्जयत अवर्जयम् अवर्जयाव अवर्जयाम। आत्मनेपदपक्षे अवर्जयता अवर्जयेताम् अवर्जयन्त अवर्जयथाः अवर्जयेथाम् अवर्जयध्वम् अवर्जये अवर्जयावहि अवर्जयामहि। ततः विधिलिङ्गिपरस्मैपदपक्षे वर्जयेत् वर्जयेतां वर्जयेयुः वर्जयेः वर्जयेतं वर्जयेत वर्जयेयं वर्जयेव वर्जयेम। आत्मनेपदपक्षे वर्जयेत वर्जयेयातां वर्जयेरन् वर्जयेथाः वर्जयेयाथां वर्जयेध्वं वर्जयेय वर्जयेवहि वर्जयेमहि। ततः आशीलिङ्गिपरस्मैपदपक्षे वर्ज्यात् वर्ज्यास्तां वर्ज्यासुः वर्ज्याः वर्ज्यास्तं वर्ज्यास्ता वर्ज्यासं वर्ज्यास्व वर्ज्यास्म। आत्मनेपदपक्षे वर्जयीषीष्ट वर्जयीषीयास्तां वर्जयीषीरन् वर्जयीषीष्ठाः वर्जयीषीयास्थां वर्जयीषीध्वं वर्जयीषीय वर्जयीषीवहि वर्जयीषीमहि। ततः लुङिपरस्मैपदपक्षे अविवृजत् अविवृजताम् अविवृजन् अविवृजः अविवृजतम् अविवृजत अविवृजम् अविवृजाव अविवृजाम। आत्मनेपदपक्षे अविवृजत अविवृजेताम् अविवृजन्त अविवृजथाः अविवृजेथाम् अविवृजध्वम् अविवृजे अविवृजावहि अविवृजामहि इति अत्र रूपाणि भवन्ति। लुङि प्रकृते उर्वृत इति व्यवस्था अस्माभिः स्मर्तव्या भवति।
णौ चङ्युपधायः ऋवर्णस्य वा ऋकारादेशो भवति इति तस्य अर्थः भवति। अस्तु, ततः लृङि परस्मैपदपक्षे अवर्जयिष्यत्, अवर्जयिष्यताम्, अवर्जयिष्यन्, अवर्जयिष्यः, अवर्जयिष्यतम्, अवर्जयिष्यत, अवर्जयिष्यम्, अवर्जयिष्याव, अवर्जयिष्याम। आत्मनेपदपक्षे अवर्जयिष्यत, अवर्जयिष्येताम्, अवर्जयिष्यन्त, अवर्जयिष्यथाः, अवर्जयिष्येथाम्, अवर्जयिष्यध्वम्, अवर्जयिष्ये, अवर्जयिष्यावहि, अवर्जयिष्यामहि। ततः णिजभावपक्षे लटि वर्चति, वर्चतः, वर्चन्ति, वर्चसि, वर्चथः, वर्चथ, वर्चामि, वर्चावः, वर्चामः। ततः लिटि तत्र ववर्ज ववृजतुः, ववृजुः, ववर्जिथ ववृजथुः, वव्रज, ववर्ज वव्रजिव, वव्रजिम। लुटि वर्जिता, वर्जितारो, वर्जितारः, वर्जितासि, वर्जितास्थः, वर्जितास्था, वर्जितास्मि, वर्जितः स्वः, वर्जिता स्मः। लृटि वर्जिष्यति, वर्जिष्यतः, वर्जिष्यन्ति, वर्जिष्यसि, वर्जिष्यथः, वर्जिष्यथः, वर्जिष्यामि, वर्जिष्यावः, वर्जिष्यामः। लोटि वर्जतु, वर्जतात्, वर्जतां, वर्जन्तु, वर्ज, वर्जतात्, वर्जतं, वर्जत, वर्जानि, वर्जाव, वर्जाम। लङि अवर्जत्, अवर्जताम्, अवर्जन्, अवर्जः, अवर्जतम्, अवर्जत, अवर्जम्, अवर्जाव, अवर्जाम। विधिलिङि वर्जेत्, वर्जेतां, वर्जेयुः, वर्जेः, वर्जेतं, वर्जेत, वर्जेयं, वर्जेव, वर्जेम। आशीर्लिङि वृज्यात्, वृज्यास्तां, वृज्यासुः, वृज्याः, वृज्यास्तं, वृज्यास्त, वृज्यासं, वृज्यास्व, वृज्यास्म। लुङि अवर्जीत्, अवर्जिष्णाम्, अवर्जिषुः, अवर्जीः, अवर्जिष्टम्, अवर्जिष्ट, अवर्जिषम्, अवर्जिष्व, अवर्जिष्म। लृङि अवर्जिष्यत्, अवर्जिष्यताम्, अवर्जिष्यन्, अवर्जिष्यः, अवर्जिष्यतम्, अवर्जिष्यत, अवर्जिष्यम्, अवर्जिष्याव, अवर्जिष्याम इति इमानि रूपाणि अत्र भवन्ति। ततः अग्रे धातुः भवति वृञ आवरणे। अस्य वारयति, वरति, वरते, वरिता, वरीता इत्यादीनि रूपाणि दृश्यन्ते, सविकल्पानि, सविकल्पकानि कानिचन। अस्तु, व्याख्याता कथयति वरिता, वरीता। अस्तु, तद् लुड नाम अणिजभावपक्षे अग्रे वक्ष्यते। अत्र आम् अयं धातुः उरु इति, ततः णिचि सति उपधः वृद्धौ च सत्यां वारि इति धातुः अत्र सिद्धः भवति। अस्तु, तत्र रूपाणि वदामः। लटि परस्मैपदपक्षे वारयति, वारयतः, वारयन्ति, वारयसि, वारयथः, वारयथ, वारयामि, वारयावः, वारयामः। अपि च धातोः प्रकृते ङित्करणस्य प्रयोजनं द्रष्टव्यम्। यतोहि णिचश्च इति अस्ति एव खलु। आमामां, सत्यं सत्यं। ङित्करणस्य प्रयोजनमस्ति यत् णिजभावपक्षे अपि उभयपदित्वमस्य धातोः भवतु इति, एवं खलु। अस्तु, णिचि सति तु णिचश्च इत्यनेन उभयपदित्वमस्ति एव, णिजभावपक्षे अपि उभयपदित्वं भवतु, अतः वरते इत्यपि उक्तवान् मूले। अस्तु, रूपाणि आदौ णिच् पक्षे वदामः। तत्र लटि परस्मैपदपक्षे वारयति, वारयतः, वारयन्ति, वारयसि, वारयथः, वारयथ, वारयामि, वारयावः, वारयामः। आत्मनेपदपक्षे वारयते, वारयते, वारयन्ते, वारयसे, वारयेथे, वारयध्वे, वारये, वारयावहे, वारयामहे। लिटि परस्मैपदपक्षे वारयाञ्चकार, वारयाञ्चक्रतुः, वारयाञ्चक्रुः, वारयाञ्चक्रथ, वारयाञ्चक्रतुः, वारयाञ्चक्र, वारयाञ्चकार, वारयाञ्चक्र, वारयाञ्चकृ, वारयाञ्चक्रम। ततः भुवि लिटि वारयां बभूव, वारयां बभूवतुः, वारयां बभूवुः, वारयां बभूविथ, वारयां बभूवतुः, बभूवथुः, वारयां बभूव, वारयां बभूव, वारयां बभूविव, वारयां बभूविम। असिल्टि
वारयामास वारयामासतुः वारयामासुः वारयामासिथ वारयामासतुः वारयामास वारयामास वारयामासिव वारयामासिम आत्मनेपदपक्षे वारयाञ्चक्रे वारयाञ्चक्राते वारयाञ्चक्रिरे वारयाञ्चक्रुषे वारयाञ्चक्राथे वारयाञ्चक्रुढ्वे वारयाञ्चक्रे वारयाञ्चक्रुभे वारयाञ्चक्रुमहे लुटिपरस्मैपदपक्षे वारयिता वारयितारो वारयितारः वारयितासि वारयितास्थः वारयितास्था वारयितास्मि वारयितास्वः वारयितास्मः आत्मनेपदपक्षे वारयिता वारयितारो वारयितारः वारयितासे वारयितासाथे वारयिताध्वे वारयिताहे वारयितास्वहे वारयितास्महे लृटिपरस्मैपदपक्षे वारयिष्यति वारयिष्यतः वारयिष्यन्ति वारयिष्यसि वारयिष्यथः वारयिष्यथः वारयिष्यामि वारयिष्यावः वारयिष्यामः आत्मनेपदपक्षे वारयिष्यते वारयिष्येते वारयिष्यन्ते वारयिष्यसे वारयिष्येथे वारयिष्यध्वे वारयिष्ये वारयिष्यावहे वारयिष्यामहे लोटिपरस्मैपदपक्षे वारयतु वारयतात् वारयतां वारयन्तु वारय वारयत्तात् वारयतं वारयत वारयाणि वारयाव वारयाम आत्मनेपदपक्षे वारयतां वारयेतां वारयन्तां वारयस्व वारयेतां वारयध्वं वारये वारयै वारयावहै वारयामहै लङिपरस्मैपदपक्षे अवारयत् अवारयताम् अवारयम् अवारयः अवारयतम् अवारयत अवारयम् अवारयाव अवारयाम आत्मनेपदपक्षे अवारयता अवारयेताम् अवारयन्त अवारयथाः अवारयेथाम् अवारयध्वम् अवारये अवारयावहि अवारयामहि विधिलिङ्गिपरस्मैपदपक्षे वारयेत वारयेतां वारयेयुः वारयेः वारयेतं वारयेत वारयेयं वारयेव वारयेम आत्मनेपदपक्षे वारयेत वारयेयातां वारयेरन् वारयेथाः वारयेयाथां वारयेध्वं वारयेय वारयेवहि वारयेमहि ततः आशीलिङ्गिपरस्मैपदपक्षे वार्यात् वार्यास्तां वार्यासुः वार्याः वार्यास्तं वार्यास्त वार्यासं वार्यास्व वार्यास्म आत्मनेपदपक्षे वारयिषीष्ट वारयिषीयास्तां वारयिषीरन् वारयिषीष्ठाः वारयिषीयास्थां वारयिषीढ्वं वारयिषीय वारयिषीवहि वारयिषीमहि ततः लुङिपरस्मैपदपक्षे अवीवरत् अवीवरताम् अवीवरन् अवीवरः अवीवरतम् अवीवरत अवीवरम् अवीवर अवीवराव अवीवराम आत्मनेपदपक्षे अवीवरत अवीवरेताम् अवीवरन्त अवीवरथाः अवीवरेथाम् अवीवरध्वम् अवीवरे अवीवरावहि अवीवरामहि ततः लृङि अवारयिष्यत् अवारयिष्यताम् अवारयिष्यन् अवारयिष्यः अवारयिष्यतम् अवारयिष्यत अवारयिष्यम् अवारयिष्याव अवारयिष्याम आत्मनेपदपक्षे अवारयिष्यत अवारयिष्येताम् अवारयिष्यन्त अवारयिष्यथाः अवारयिष्येथाम् अवारयिष्यध्वम् अवारयिष्ये अवारयिष्यावहि अवारयिष्यामहि इति णिच्पक्षे रूपाणि भवन्ति इदानीं णिजभावपक्षे आदौ तत्रापि परस्मैपदे पदपक्षे रूपाणि वयं वदामः तत्र लटिपरस्मैपदपक्षे वरति वरतः वरन्ति वरसि वरथः वरथ वरामि वरावः वरामः आत्मनेपदपक्षे ववार क्षन्तव्यः लिटि लिटि आत्मनेपद सत्यम् आदौ क्षन्तव्यः आदौ परस्मैपदपक्षे अस्तु अत्रापि तत्तत्पक्षस्य नाम तत्तत्पदी तत्तत्पदं तत्तद्लकारे वदन्तः गच्छामः अन्यथा भ्रमः स्यात् भ्रमः तु न भवति परन्तु णिचि सति अपि तथैव अस्माभिः क्रियमाणमस्ति खलु अस्तु तर्हि लटि आत्मनेपदपक्षे वदामि वरते वरेते वरन्ते वरसे वरेथे वरध्वे वरे वरावहे वरामहे लिटि परस्मैपदपक्षे ववार वव्रतुः वव्रुः ववरिथ वव्रथुः ववर वव्र ववार ववर वव्रिव वव्रिम एवं खलु इति परस्मैपदपक्षे आत्मनेपदपक्षे वव्रे वव्राते वव्रिरे वव्रिषे वव्राथे वव्रिढ्वे वव्रे वव्रिवहे वव्रिमहे
ततः आम् अग्रे लकारः भवति लुट्, तस्य परस्मैपदपक्षे अत्र वरिता वरीता इति मूले उक्तं खलु, व्याख्याता कथयति वृतो वा इति दीर्घः, एवं खलु। इटः ह्रस्वपक्षे एव आदौ रूपाणि वदामः। वरिता वरितारौ वरितारः, वरितासि वरितास्थः वरितास्था, वरितास्मि वरितास्वः वरितास्मः। इटः दीर्घपक्षे वरीता वरीतारौ वरीतारः, वरीतासि वरीतास्तः वरीतास्था, वरीतास्मि वरीतास्वः वरीतास्मः। आत्मनेपदपक्षे इटः ह्रस्वपक्षे वरिता वरितारौ वरितारः, वरीतासे वरीतासाथे वरीता नैव वरितासे वरितासाथे वरिता, पुनः वदामि ह्रस्वपक्षे वरिता वरितारौ वरितारः, वरितासे वरितासाथे वरिताद्वे, वरिताहे वरितास्वहे वरितास्महे। इदानीम् इटः दीर्घपक्षे वरीता वरीतारौ वरीतारः, वरीतासे वरीतासाथे वरीताद्वे, वरीताहे वरीताहे वरीतास्वहे वरीतास्महे। लृटि अपि तथैव। अतः परस्मैपदपक्षे इटः ह्रस्वपक्षे वरिष्यति वरिष्यतः वरिष्यन्ति, वरिष्यसि वरिष्यथः वरिष्यथ, वरिष्यामि वरिष्यामः वरिष्यावः वरिष्यामः। दीर्घपक्षे वरिष्यति वरिष्यतः वरिष्यन्ति, वरिष्यसि वरिष्यथः वरिष्यथ, वरिष्यामि वरिष्यावः वरिष्यामः। ततः अग्रे आत्मनेपदपक्षे इटः ह्रस्वपक्षे वरिष्यते वरिष्येते वरिष्यन्ते नैव सत्यं वरिष्यते वरिष्यते वरिष्यन्ते, वरिष्यसे वरिष्येथे वरिष्यध्वे, वरिष्ये वरिष्यावहे वरिष्यामहे। इटः दीर्घपक्षे वरिष्यते वरिष्येते वरिष्यन्ते, वरिष्यसे वरिष्येथे वरिष्यध्वे, वरिष्ये वरिष्यावहे वरिष्यामहे। ततः तत्र लोटि परस्मैपदपक्षे वरतु वरतात वरतां वरन्तु, वरवरतात वरतं वरत, वराणि वराव वराम। आत्मनेपदपक्षे वरतां वरेतां वरन्ताम्, एवं खलु। वरस्व वरेथां वरध्वं, वरै वरावहै वरामहै। ततः लङि परस्मैपदपक्षे अवरत् अवरताम् अवरन्, अवरः अवरतम् अवरत, अवरम् अवराव अवराम। आत्मनेपदपक्षे अवरता अवरेताम् अवरन्ता, अवरथाः अवरेथाम् अवरध्वम्, अवरे अवरावहि अवरामहि। विधिलिङि परस्मैपदपक्षे वरेत् वरेतां वरेयुः, वरेः वरेतं वरेत, वरेयं वरेव वरेम। आत्मनेपदपक्षे वरेता वरेयातां वरेयुः नैव वरेत वरेयातां वरेरन्, वरेधाः वरेयाथां वरेध्वं, वरेय वरेवहि वरेमहि। आशीर्लिङि व्रियात् इति कथयति व्याख्याता। तत्र रिङ्क्षयग्लिङ्षु इत्यनेन ऋगादेशः भवति। अतः व्रियात् व्रियास्तां व्रियासुः, व्रियाः व्रियास्तं व्रियास्त, व्रियासं व्रियास्व व्रियास्म। व्याख्याता अग्रे कथयति आत्मनेपदे तु लिङ्सिचोरात्मनेपदेषु इति वेट्, एवं खलु। अतः रूपभेदः भवति, एवं खलु। अतः वृषीष्ट नैव इति सत्यं सत्यम्। इदानीं लृङ्लकारः खलु प्रचलति, अतः तस्य आत्मनेपदपक्षे इमानि रूपाणि वृषीष्ट वृषीयास्तां वृषीरन्, वृषीष्ठाः वृषीयास्थां वृषीध्वं, वृषीय वृषीवहि वृषीमहि, एवं खलु। ततः पक्षे वरिशीष्ट वरिशीयास्तां वरिशीरन्, वरिशीष्ठाः वरिशीयास्थां वरिशीध्वं, वरिशीय वरिशीवहि वरिशीमहि। ततः अग्रे लुङ्लकारः भवति। तस्य तत्र व्याख्याता किम् उक्तवान्, वृषीष्ट वरिशीष्ट कथयति इडभावपक्षे उश्चिति कित्वान् न गुणः न नीति इटो न दीर्घः। औरुता औरुता इति तत्र नाम लुङि रूपाणि उच्यमानानि सन्ति। अत्र इटपक्षे अपि विकल्पः, तदभावपक्षे तु एकविधानि रूपाणि भवन्ति। अस्तु, तत्र
परस्मैपदपक्षे अवरीत अवरिष्टाम् अवरिषुः अवरीः अवरिष्टम् अवरिष्ट अवरिषम् अवरिष्व अवरिष्म। आत्मनेपदपक्षे अवरिष्ट अवरिषातां क्षन्तव्यः। तत्र एवं नाम आत्मनेपदपक्षे रूपभेदः अस्ति। तत्र एवं तत्र अवरिष्ट अवरिषाताम् अवरिषत अवरिष्ठाः अवरिषाताम् अवरिढ्वम् अवरिषि अवरिष्वहि अवरिष्महि। ततः पक्षे अवृता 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 अवृतान् अवृतन् अवृतः अवृता अवृतः अवृतम् अवृता अवृतम् अवृताव अवृताम। नैव आत्मनेपदपक्षे खलु अवृता अवृतेतां नैव अवृताम् अवृतन्त अवृथाः अवृतेताम् अवृतध्वम् अवृते अवृतावहि अवृतामहि इति रूपाणि। अस्तु। ततः लृङि परस्मैपदपक्षे इटः अभावपक्षे अवरिष्यत् अवरिष्यताम् अवरिष्यन् अवरिष्यः अवरिष्यतम् अवरिष्यत अवरिष्यम् अवरिष्याव अवरिष्याम। नैव इटः दीर्घपक्षे अवरीष्यत् अवरीष्यताम् अवरीष्यन् अवरीष्यः अवरीष्यतम् अवरीष्यत अवरीष्यम् अवरीष्याव अवरीष्याम। ततः लृङि परस्मैपदपक्षे अवरिष्यत अवरिष्येताम् अवरिष्यन्त अवरिष्यथाः अवरिष्येथाम् अवरिष्यध्वम् अवरिष्ये अवरिष्यावहि अवरिष्यामहि। इटः दीर्घपक्षे अवरीष्यत अवरीष्येताम् अवरीष्यन्त अवरीष्यथाः अवरीष्येथाम् अवरीष्यध्वम् अवरीष्ये अवरीष्यावहि अवरीष्यामहि। व्याख्यात्र अवृत इति लुङः एकमेव रूपं प्रदत्तम्। अस्तु। इति आहत्य सर्वविधानि अपि रूपाणि अस्य धातोः भवन्ति। इदानीम् अग्रिमः धातुः द्रष्टव्यः वर्तते। ध्रुवयोहानो। एवं खलु मूले जारयति जरति जरिता जरीता इत्यादीनि रूपाणि दत्तानि सन्ति। अन्यानि रूपाणि तु अस्माभिः कथनीयानि। तत्र णिचि वृद्धौ च जारि इति धातुः अत्र सिद्धः भवति। तत्र लटि परस्मैपदपक्षे णिचि जारयति जारयतः जारयन्ति जारयसि जारयथः जारयथ जारयामि जारयावः जारयामः। आत्मनेपदपक्षे जारयते जारयेते जारयन्ते जारयसे जारयेथे जारयध्वे जारये जारयावहे जारयामहे। ततः लिटि परस्मैपदपक्षे जारयाञ्चकार जारयाञ्चकृतुः जारयाञ्चक्रुः जारयाञ्चक्रथ जारयाञ्चक्रथुः जारयाञ्चक्र जारयाञ्चकार जारयाञ्चक्र जारयाञ्चकृ जारयाञ्चकृम। ततः अग्रे भुविलिटि जारयां बभूव जारयां बभूवतुः जारयां बभूवुः जारयां बभूविथ जारयां बभूवथुः जारयां बभूव जारयां बभूव जारयां बभूविव जारयां बभूविम। असिलिटि जारयामास जारयामासतुः जारयामासुः जारयामासिथ जारयामासथुः जारयामास जारयामास जारयामासिव जारयामासिम। आत्मनेपदपक्षे जारयाञ्चक्रे जारयाञ्चक्राते जारयाञ्चक्रिरे जारयाञ्चकृषे जारयाञ्चक्राथे जारयाञ्चकृढ्वे जारयाञ्चक्रे जारयाञ्चकृवहि जारयाञ्चकृमहे। ततः लुटि परस्मैपदपक्षे जारयिता जारयितारौ जारयितारः जारयितासि जारयितास्थः जारयितास्था जारयितास्मि जारयितास्वः जारयितास्मः। आत्मनेपदपक्षे जारयिता जारयितारौ जारयितारः जारयितासे जारयितासाथे जारयिताध्वे जारयिताहे जारयितास्वहे जारयितास्महे। ततः लृटि जारयिष्यति जारयिष्यतः जारयिष्यन्ति जारयिष्यसि जारयिष्यथः जारयिष्यथः जारयिष्यामि जारयिष्यावः जारयिष्यामः। इति परस्मैपदपक्षे जारयिष्यते जारयिष्येते जारयिष्यन्ते
जारयिष्यसे जारयिष्येथे जारयिष्यध्वे जारयिष्ये जारयिष्यावहे जारयिष्यामहे इति आत्मनेपदपक्षे। ततः लोटि परस्मैपदपक्षे जारयतु जारयतात जारयतां जारयन्तु जारय जारयतात जारयतं जारयत जारयाणि जारयाव जारयाम आत्मनेपदपक्षे जारयतात जारयतां जारयेतां जारयन्तां जारयस्व जारयेथां जारयध्वं जारयै जारयावहै जारयामहै। ततः लङि परस्मैपदपक्षे अजारयत् अजारयताम् अजारयन् अजारयः अजारयतम् अजारयत अजारयम् अजारयाव अजारयाम आत्मनेपदपक्षे अजारयत अजारयेताम् अजारयन्त अजारयथाः अजारयेथाम् अजारयध्वम् अजारये अजारयावहि अजारयामहि। ततः विधिलिङि परस्मैपदपक्षे जारयेत् जारयेतां जारयेयुः जारयेः जारयेतं जारयेत जारयेयं जारयेव जारयेम आत्मनेपदपक्षे जारयेत जारयेयातां जारयेरन् जारयेथाः जारयेयाथां जारयेध्वं जारयेय जारयेवहि जारयेमहि। ततः आश्रिलिङि परस्मैपदपक्षे जार्यात् जार्यास्तां जार्यासुः जार्याः जार्यास्तं जार्यास्त जार्यासं जार्यास्व जार्यास्म आत्मनेपदपक्षे जारयीषीष्ट जारयीषीयास्तां जारयीषीरन् जारयीषीय जारयीषीयास्तं जारयीषीयास्त एवं जारयीषीयास्तां जारयीषीयास्थां जारयीषीध्वम् उत्तमपुरुषे जारयीषीय जारयीषीवहि जारयीषीमहि। ततः लुङि परस्मैपदपक्षे अजीजरत् अजीजरताम् अजीजरन् अजीजरः अजीजरतम् अजीजरत अजीजरम् अजीजराव अजीजराम आत्मनेपदपक्षे अजीजरत अजीजरेताम् अजीजरन्त अजीजरथाः अजीजरेथाम् अजीजरध्वम् अजीजरे अजीजरावहि अजीजरामहि इति णिच् पक्षे रूपाणि। णिजभावपक्षे तु अत्र परस्मैपदिनि एव भवन्ति रूपाणि, यतोहि अयं धातुः पूर्वधातुवत् ङित् नास्ति। अस्तु, ततः लटि जरति जरतः जरन्ति जरसि जरथः जरथः जरामि जरावः जरामः। लिटि जजार जजरतुः जजरुः जजरिथ जजरथुः जजर जजार जजर जजरिव जजरिम वृतो वा इत्यपि यत्र स्मर्तव्यम्। अतः तत्र मूले जरिता जरीता इति रूपद्वयम् उक्तं वर्तते। तत्र इटः ह्रस्वपक्षे जरिता जरितारौ जरितारः जरितासि जरितास्थः जरितास्थ जरितास्मि जरितास्वः जरितास्मः। इटः दीर्घपक्षे जरीता जरीतारौ जरीतारः जरीतासि जरीतास्थः जरीतास्थ जरीतास्मि जरीतास्वः जरीतास्मः। ततः लुटि परस्मैपदपक्षे नैव एवं तत्र सत्यं सम्पन्नानि खलु रूपाणि। लृटि परस्मैपदपक्षे इति वक्तव्यं। जरिष्यति जरिष्यतः जरिष्यन्ति जरिष्यसि जरिष्यथः जरिष्यथ जरिष्यामि जरिष्यावः जरिष्यामः आत्मनेपदपक्षे जरीष्यति जरीष्यतः जरीष्यन्ति जरीष्यसि जरीष्यथः जरीष्यथ जरीष्यामि जरीष्यावः जरीष्यामः। क्षन्तव्यः इटः दीर्घपक्षे इति वक्तव्यं। लोटि जरतु जरतात् जरतां जरन्तु जरजरतात् जरतं जरत जराणि जराव जराम। लङि अजरत् अजरताम् अजरत् अजरः अजरतम् अजरत अजरम् अजराव अजराम। विधिलिङि जरेज्जरेतान् जरेयुः जरेः जरेतं जरेत जरेयं जरेव जरेम। आश्रिलिङि रिङ्क्षयग्लिङ्क्षु इति स्मर्तव्यम्। अतः ज्रियात् ज्रियास्तां ज्रियासुः ज्रियाः ज्रियास्तं ज्रियास्त ज्रियासं ज्रियास्व ज्रियास्म। लुङि अजारीर् अजारिष्टाम् अजारिषुः अजारीः अजारिष्टम् अजारिष्ट अजारिषम् अजारिष्व अजारिष्म। ततः लृङः परस्मैपदपक्षे अजरिष्यत् अजरिष्यताम् अजरिष्यन् अजरिष्यः अजरिष्यतम् अजरिष्यत अजरिष्यम् अजरिष्याव अजरिष्याम। आत्मनेपदपक्षे क्षन्तव्यः इटः दीर्घपक्षे अजरीष्यत् अजरीष्यताम् अजरीष्यन् अजरीष्यः अजरीष्यतम् अजरीष्यत
अजरीष्यम् अजरीष्याव अजरीष्याम इति इमानि रूपाणि जृवयोहानौ इति धातोः भवन्ति चुरादिस्थस्य। पूर्वं प्रकरणान्तरे अयं धातुः अस्माभिः पठितः। प्रकरणान्तरे नाम विकरणान्तरे। अग्रिमः धातुः भवति ज्रि च, नाम वयोहान्यर्थे ज्रि इत्यपि धातुः भवति। तत्र व्याख्याता कथयति ह्रस्वान्तोऽयं, नाम अयं धातुः ह्रस्वान्तः वर्तते। तत्र जराययति जरयति जरेता इति इमानि रूपाणि कानिचन मूले दत्तानि सन्ति। अस्तु, णिचि वृद्धौ आयादेशे जरायि इति धातुः अत्र भवति। अस्य रूपाणि वदामः। लटिपरस्मैपदपक्षे जराययति जराययतः जराययन्ति जराययसि जराययथः जराययथः जराययामि जराययावः जराययामः। आत्मनेपदपक्षे जराययते जराययेते जराययन्ते जराययसे जराययेथे जराययध्वे जरायये जराययावहे जराययामहे। लिटिपरस्मैपदपक्षे जराययाञ्चकार जराययाञ्चक्रतुः क्षन्तव्यः, सम्यगेव, जराययाञ्चकार जराययाञ्चक्रतुः जराययाञ्चक्रुः जराययाञ्चकर्थ जराययाञ्चक्रतुः जराययाञ्चक्र जराययाञ्चकार जराययाञ्चक्र जराययाञ्चकृव जराययाञ्चकृम। भुविलिटि जराययां बभूव जराययां बभूवतुः जराययां बभूवुः जराययां बभूविथ जराययां बभूवथुः जराययां बभूव जराययां बभूव जराययां बभूविव जराययां बभूविव। असिलिटि जराययामास जराययामासतुः जराययामासुः जराययामासिथ जराययामासथुः जराययामास जराययामास जराययामासिव जराययामासिम। समीचीनं। ततः आत्मनेपदपक्षे जराययाञ्चक्रे जराययाञ्चक्राते जराययाञ्चक्रिरे जराययाञ्चकृषे जराययाञ्चक्राथे जराययाञ्चकृढ्वे जराययाञ्चक्रे जराययाञ्चकृवहे जराययाञ्चकृमहे। ततः लुटिपरस्मैपदपक्षे जराययिता जराययितारौ जराययितारः जराययितासि जराययितास्थः जराययितास्थः जराययितास्मि जराययितास्वः जराययितास्मः। आत्मनेपदपक्षे जराययिता जराययितारौ जराययितारः जराययितासे जराययितासाथे जराययिताद्वे जराययिताहे जराययितास्वहे जराययितास्महे। लृटिपरस्मैपदपक्षे जराययिष्यति जराययिष्यतः जराययिष्यन्ति जराययिष्यसि जराययिष्यथः जराययिष्यथः जराययिष्यामि जराययिष्यावः जराययिष्यामः। आत्मनेपदपक्षे जराययिष्यते जराययिष्येते जराययिष्यन्ते जराययिष्यसे जराययिष्येथे जराययिष्यध्वे जराययिष्ये जराययिष्यावहे जराययिष्यामहे। ततः लोटिपरस्मैपदपक्षे क्षन्तव्यः, सत्यं सत्यं, लोटिपरस्मैपदपक्षे जराययतु जराययतात् जराययतां जराययन्तु जरायय जराययतात् जराययतं जराययतात् जराययाणि जराययाव जराययाम। आत्मनेपदपक्षे जराययतां जराययेतां जराययन्तां जराययस्व जराययेतां जराययध्वं जराययै जराययावहै जराययामहै। ततः लङिपरस्मैपदपक्षे अज्राययत् अज्राययताम् अज्राययन् अज्राययः अज्राययतम् अज्राययत अज्राययम् अज्राययाव अज्राययाम। आत्मनेपदपक्षे अज्राययत अज्राययेताम् अज्राययन्त अज्राययथाः अज्राययेताम् अज्राययध्वम् अज्रायये अज्राययावहि अज्राययामहि। ततः विधिलिङ्गिपरस्मैपदपक्षे जराययेत् जराययेतां जराययेयुः जराययेः जराययेतं जराययेत जराययेयं जराययेव जराययेम। आत्मनेपदपक्षे जराययेत जराययेयातां जराययेरन् जराययेथाः जराययेयाथां जराययेध्वम् जराययेय जराययेवहि जराययेमहि। ततः आशीलिङ्गिपरस्मैपदपक्षे
ज्रायात् ज्रायास्तां ज्रायासुः ज्रायाः ज्रायास्तं ज्रायास्ता ज्रायासं ज्रायास्व ज्रायास्म आत्मनेपदपक्षे ज्राययीषीष्ट ज्राययीषीयास्तां ज्राययीषीरन् ज्राययीषीष्ठाः ज्राययीषीयास्तां ज्राययीषीढ्वं ज्राययीषीय ज्राययीषीवहि ज्राययीषीमहि ततः अग्रे लुङ्लकारः भवति तस्य परस्मैपदपक्षे अजिज्रयत् अजिज्रयताम् अजिज्रयन् अजिज्रयः अजिज्रयतम् अजिज्रयत अजिज्रयम् अजिज्रयाव अजिज्रयाम आत्मनेपदपक्षे अजिज्रयत अजिज्रयेताम् अजिज्रयन्त अजिज्रयथाः अजिज्रयेथाम् अजिज्रयध्वम् अजिज्रये अजिज्रयावहि अजिज्रयामहि ततः आशीलिङ्गे परस्मैपदपक्षे अज्रायिष्यत् अज्रायिष्यताम् अज्राययिष्यत् अज्राययिष्यत्ताम् अज्राययिष्यन् अज्राययिष्यः अज्राययिष्यतम् अज्राययिष्यत अज्राययिष्यम् अज्राययिष्याव अज्राययिष्याम आत्मनेपदपक्षे अज्राययिष्यत अज्राययिष्येताम् अज्राययिष्यन्त अज्राययिष्यथाः अज्राययिष्येथाम् अज्राययिष्यध्वम् अज्राययिष्ये अज्राययिष्यावहि अज्राययिष्यामहि ततः णिजभावपक्षे लटि मूले ज्रयति इति रूपं ज्रेता इति च लुटि दत्तम् अस्ति क्रमशः वदामः ज्रयति ज्रयतः ज्रयन्ति ज्रयसि ज्रयथः ज्रयथः ज्रयामि ज्रयावः ज्रयामः लिटि जिज्राय जिज्रीयतुः जिज्रीयुः जिज्रयिथ जिज्रीयथुः जिज्रिय जिज्राय जिज्रय जिज्रीव जिज्रीम लुटि ज्रेता ज्रेतारौ ज्रेतारः ज्रेतासि ज्रेतास्थः ज्रेतास्थ ज्रेतास्मि ज्रेतास्वः ज्रेतास्मः लृटि ज्रेष्यति ज्रेष्यतः ज्रेष्यन्ति ज्रेष्यसि ज्रेष्यथः ज्रेष्यथ ज्रेष्यामि ज्रेष्यावः ज्रेष्यामः लोटि ज्रयतु ज्रयतात् ज्रयतां ज्रयन्तु ज्रय ज्रयतात् ज्रयतं ज्रयत ज्रयाणि ज्रयाव ज्रयाम लङि अज्रयत् अज्रयताम् अज्रयन् अज्रयः अज्रयतम् अज्रयत अज्रयम् अज्रयाव अज्रयाम विधिङि ज्रयेत् ज्रयेतां ज्रयेयुः ज्रयेः ज्रयेतं ज्रयेत ज्रयेयं ज्रयेव ज्रयेम आशीलिङि ज्रियात् ज्रियास्तां ज्रियासुः ज्रियाः ज्रियास्तं ज्रियास्त ज्रियासं ज्रियास्व ज्रियास्म लुङि अज्रयिषीत् अज्रयिष्टाम् अज्रयिषीत् अज्रयिष्टाम् अज्रयिषुः अज्रयिषीः अज्रयिष्टम् अज्रयिष्ट अज्रयिषम् अज्रयिष्व अज्रयिष्म लृङि अज्रेष्यत् अज्रेष्यताम् अज्रेष्यन् अज्रेष्यः अज्रेष्यतम् अज्रेष्यत अज्रेष्यम् अज्रेष्याव अज्रेष्याम ततः अग्रिमः धातुः भवति ज्रि धातोः सर्वोऽपि विशेषः सम्पन्नः अग्रिमः धातुः द्रष्टव्यः अस्ति स च एवं वर्तते ज्रि वियोजनसम्पर्चनयोः वियोजनार्थकः अयं भवति अपि च सम्पर्चनार्थकः च अयं धातुः भवति तत्र व्याख्याता कथयति ऋचवियोजने इति अनिडयं ततश्च णिजभावपक्षे नेट् तदाह रेक्तेति मूले कानिचन रूपाणि दत्तानि खलु रेचयति रेचति रेक्ता इत्यादीनि अस्तु अस्य ऋच इति धातोः तत्र णिचि लघुपदगुणे च सति रेचि इति धातुः सिद्धः भवति अत्र लटिपरस्मैपदपक्षे णिचः पक्षे रेचयति रेचयतः रेचयन्ति रेचयसि रेचयथः रेचयथ रेचयामि रेचयावः रेचयामः आत्मनेपदपक्षे रेचयते रेचयेते रेचयन्ते रेचयसे रेचयेथे रेचयद्धे रेचये रेचयावहे रेचयामहे इति इमानि अत्र रूपाणि भवन्ति लिट आरभ्यरूपाणि वयम् अग्रिमे तत्र पाठे पठिष्यामः
अद्यतनपाठः तावत् अत्रैव अस्माभिः उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवन्तो स्तूयमानोऽप्यगुणो विभ्रुविजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च चुरादिप्रकरणस्यास्य अस्माकं क्रमे एष पञ्चत्रिंशः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।